శ్రీమాత్రే నమః. మూక పంచశతి స్తుతి శతకంలోని 21వ శ్లోకం నుండి 30వ శ్లోకం వరకు. సరసవచసాం వీచి నీచి భవన్ మధుమాధురీ భరిత భువనా కీర్తిః మూర్తిర్మనోభవ జిత్వరీ जननी मनसो योग्यं भोग्यं नृणां तव जायते कथमिव विना काञ्चीभूषे कटाक्षतरङ्गितम् भ्रमरितसरित्कूले नीलोत्पलप्रभया भया नतजनतमः खण्डी तुण्डीरसीम्नि विजृम्भते अचलतपसा मेकः पाकः प्रसूनशरासना प्रतिभटमनोहारी नारी कुलैकशिखामणिः मधुरवचसो मन्दस्मेरा मतङ्गजगामिनः तरुणिमजुषस्तापिञ्चाभाः तमः परिपन्थिनः कुचभरनताः कुर्युः भद्रं कुरङ्गविलोचनाः कलितकरुणाः काञ्ची भाजः कपालिमहोत्सवाः कमलसुषमाकक्ष्या रोहे विचक्षणवीक्षणाः कुमुदसुकृतक्रीडा चूडालकुन्तलबन्धुराः रुचिररुचिभिस्तापिञ्च श्री प्रपञ्चनचुञ्चवः पुरविजयनः कम्पातीरे स्फुरन्ति मनोरथाः कलितरतयः काञ्ची लीलाविधौ कविमण्डली वचनलहरी वासन्तीनां वसन्तविभूतयः कुशलविधये भूया सुर्मे कुरङ्गविलोचनाः कुसुमविशिखारातेः अक्ष्णां कुतूहलविभ्रमाः कबलिततमस्काण्डाः तुण्डीरमण्डलमण्डनाः सरसिजवनीसन्तानानाम् अरुन्तुदशेखराः नयनसरणेर्नेदीयां सह कदानुभवन्ति मे तरुणजलदश्यामाः शम्भोस्तपः फलविभ्रमाः आचरममिषं दीनं मीनध्वजस्य मुखश्रिया सरसिजभुवो यानं म्लानं गतेन च मञ्जुना त्रिदशसदसामन्नं खिन्नं गिरा च वितन्वती तिलकयति सा कम्पातीरं त्रिलोचनसुन्दरी जननी भुवने चङ्क्रम्येऽहं कियन्तमनेहसं कुपुरुषकरभ्रष्टैः दुष्टैर्धनैरुदरं भरिः तरुणकरुणे तन्द्रा शून्ये तरङ्गयलोचने नमति मयि ते किञ्चेत् काञ्चीपुरी मणिदीपिके मुनिजनमनः पेटी रत्नं स्फुरत्करुणानटी विहरणकला गेहं काञ्चीपुरी मणिभूषणम् जगति महतो मोहव्याधेः नृणां परमौषधम् पुरहरदृशां साफल्यं मे पुरः
परिजृम्भताम् मुनिजनमनोधाम्ने धाम्नेव व्योमयजाह्नवी हिमगिरितटप्राग्भाराय अक्षराय परमात्मने विहरणजुषे काञ्चीदेशे महेश्वरलोचना त्रितयसरसक्रीडा सौधाङ्गणाय नमो नमः।